केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। विषयः साहित्यदर्पणस्य प्रथमः परिच्छेदः, तृतीयः ध्वनिपाठः। गतपाठे वयं काव्यस्य प्रयोजनं किम्, विश्वनाथेन काव्यप्रयोजनं किम् उक्तं वर्तते इति च अवलोकितवन्तः। तत्र तावत् धर्मार्थकाममोक्षाः काव्यस्य प्रयोजनम् इति विश्वनाथेनोक्तं। काव्यात् धर्मः कथं लभ्यते, काव्यात् अर्थः कथं लभ्यते, काव्यात् कामः कथं लभ्यते, काव्यात् मोक्षश्च कथं लभ्यते इति वयं दृष्टवन्तः। एवं कृते मनसि शंका भवेत्, तर्हि वेदादीनां प्रयोजनं किम्? वेदादिभ्यः अपि चतुर्वर्गफलप्राप्तिः जायते खलु इति। अतः अग्रे विश्वनाथः तदेव कथयति। कथं चतुर्वर्गफलप्राप्तिर्हि, पंक्तिं पश्यामः। चतुर्वर्गफलप्राप्तिर्हि वेदादिशास्त्रेभ्यो नीरसतया दुःखादेव परिणतबुद्धीनाम् एव जायते, परमानन्दसन्दोहजनकतया सुखादेव मन्दमतीनाम् अपि पुनः काव्यादेव इति। तर्हि चतुर्वर्गफलप्राप्तिः वेदादिशास्त्रेभ्यः अपि जायते, इत्युक्ते वेदादिशास्त्रद्वारा अपि जायते, काव्यद्वारा अपि जायते। परन्तु तत्र महान् भेदः अस्ति। अनयोः कयोः, वेदादिशास्त्रेभ्यः चतुर्वर्गफलप्राप्तेः, काव्यात् चतुर्वर्गफलप्राप्तेः च अन्तरं महत् अस्ति। तदेव दर्शयति। इदं सम्यक्तया मनसि धारणीयं, प्रतिपदमपि मनसि धारणीयं। पश्यन्तु, चतुर्वर्गफलप्राप्तिर्हि, चतुर्वर्गाः के वयं जानीमः, धर्मार्थकाममोक्षाः। वेदादिशास्त्रेभ्यः कथं जायते? नीरसतया। वेदपठनेन आनन्दः न भवति। प्रातः शीघ्रम् उत्थाय शैत्यकालेपि शीतलजलेन स्नात्वा यः श्रद्धया वेदं पठति सः एव चतुर्वर्गफलं प्राप्तुं शक्नोति। वेदपठनं नाम नीरसं भवति इति विश्वनाथः वदति। वेदे महान् आदरः तस्यापि वर्तते, वेदे आदरः नास्ति इति न चिन्तनीयं। परन्तु वेदात् धर्मार्थकाममोक्षप्राप्तिः एवं कष्टेन भवति, पुनः दुःखात् एव। वेदपठनं, वेदस्य अध्ययनं, शास्त्राणां पठनं बहु क्लेशकरं भवति, दुःखं भवति, तेन सुखं नोत्पद्यते वेदानां पठने। इत्युक्ते वेदं पठति चेत् दुःखं भवति इति नार्थः। यथा काव्यपठनेन आनन्दः लभ्यते, सुखं लभ्यते, तद्वत् वेदपठनेन सुखं न लभ्यते, अपि तु कष्टेन एव वेदं सर्वे पठन्ति। पुनः वेदः शास्त्राणि च कीदृशानि, तानि ज्ञातुं के प्रभवन्ति? शास्त्राणि ज्ञातुं ये परिणतबुद्धयः भवन्ति। परिणतबुद्धयः इत्युक्ते चतुरमतयः, ते एव शक्नुवन्ति।
ये तावत् मन्दमतयः भवन्ति, बुद्धिः मन्दा भवति, तीक्ष्णा न भवति, ते वेदम् अध्येतुं शास्त्राणि अवगन्तुं वा न शक्नुवन्ति। अतः चतुर्वर्गफलप्राप्तिर्हि वेदादिशास्त्रेभ्यो नीरसतया दुःखादेव परिणतबुद्धीनाम् एव जायते। अत्र एव इति यत् पदम् अस्ति तद् बहु प्रमुखं वर्तते। परिणतबुद्धीनाम् एव जायते, मन्दमतीनां तु कदापि न जायते इत्यर्थः। तर्हि काव्यात् चतुर्वर्गफलप्राप्तिः कथं भवति? अग्रिमपङ्क्तिं पश्यामः, तत्रैव अस्ति। परमानन्दसन्दोहजनकतया सुखादेव मन्दमतीनाम् अपि पुनः काव्यादेव। परमानन्दसन्दोहजनकतया यदा काव्यं पठामः तदानीम् अस्माभिः रसः आस्वाद्यते। रसास्वादनेन काव्यं सुन्दरं दृश्यते। यथा वेदः नीरसः अस्ति तद्वद् काव्यं नीरसं नास्ति, काव्यं सरसम् अस्ति। सः रसः अस्माभिः सुखेन आस्वाद्यते। अतः परमानन्दसन्दोहजनकतया सुखादेव मन्दमतीनाम् अपि। अत्र अपि इति शब्दः प्रधानः। कः अर्थः? मन्दमतीनाम् अपि। ये तावत् मन्दमतयः भवन्ति, येषां बुद्धिः चतुरा न भवति, तीक्ष्णा न भवति, तादृशानाम् अपि चतुर्वर्गफलप्राप्तिः भवति। कस्मात्? काव्यात्, काव्येभ्यः। अतः काव्यं पठनीयं। काव्यस्य प्रयोजनम् एतद् अस्ति। केवलं चतुर्वर्गफलप्राप्तिः काव्यस्य प्रयोजनम् इति वदति चेत् तर्हि काव्यमेव किमर्थं पठनीयम्? शास्त्रेभ्यः अपि चतुर्वर्गफलप्राप्तिः भवति खलु इत्युच्यते। परन्तु शास्त्रमार्गः कठिनः अस्ति, काव्यमार्गः सुगमः अस्ति इति ज्ञापयितुम्। अत्र मन्दमतीनाम् अपि इत्युक्तम्। अपि इति पदेन किं ज्ञायते? मन्दमतीनाम् अपि काव्यात् चतुर्वर्गफलप्राप्तिः भवति। तर्हि ये परिणतबुद्धयः सन्ति, तीक्ष्णमतयः सन्ति, तेषां तु अवश्यं भवत्येव इत्यर्थः। अतः प्रथमे परिणतबुद्धीनाम् एव इति वेदादिशास्त्रेभ्यः। अत्र मन्दमतीनाम् अपि काव्यात् चतुर्वर्गफलप्राप्तिः भवति इत्युक्तम्। तर्हि कश्चन परिणतबुद्धिः अस्ति। सः वेदम् अपि पठितुं शक्नोति, वेदं पठितुम् अपि तस्य शक्तिः अस्ति, शास्त्राणि अवगन्तुम् अपि शक्तिः अस्ति, काव्यानि अवगन्तुं शक्तिः कथञ्चित् अस्ति एव। एवम् उभयमपि कर्तुं सः शक्नोति। तर्हि सः काव्यस्य अध्ययनं किमर्थं कुर्यात् इति प्रश्नः अस्माकं मनसि जायेत। तस्य उत्तरं विश्वनाथः अग्रिमपङ्क्तौ वदति। तत् पश्यामः। ननु तर्हि परिणतबुद्धिभिः सत्सु वेदशास्त्रेषु किमर्थं काव्ये यत्नः करणीयः? यत्र ननु इति आरभ्यते सः पूर्वपक्षः इति शास्त्रे उच्यते। पूर्वपक्षः इत्युक्ते ग्रन्थकारस्य मतम् एतत् न। ग्रन्थकारः एवं प्रश्नं करोति अथवा अन्यः ग्रन्थकारम् एवं पृष्टवान्, सः तद् ग्रन्थे उल्लिखति इत्यर्थः। अत्रापि ननु इत्यनेन आरम्भः अस्ति। अतः ननु तर्हि परिणतबुद्धिभिः, परिणतबुद्धयः के? ये तीक्ष्णमतयः, तैः सत्सु वेदादिशास्त्रेषु। तर्हि वेदः अस्ति, शास्त्रम् अस्ति, तेषु सत्सु वेदादिशास्त्राणि सन्ति चेदपि काव्ये किमर्थं यत्नः करणीयः? सत्यं खलु, अस्माकमपि तथा भासते।
ते तु शास्त्रमपि अवगन्तुं शक्नुवन्ति, वेदमपि पठितुं शक्नुवन्ति, तर्हि ते वेदम् एव पठेयुः, केवलं मन्दमतयः काव्यं पठेयुः इति। परन्तु तथा नास्ति। ये चतुरमतयः सन्ति, तीक्ष्णबुद्धयः सन्ति, ते अपि काव्यं पठितुं शक्नुवन्ति। किमर्थं? सुन्दरम् एकं दृष्टान्तं विश्वनाथः वदति। पङ्क्तिं पश्यामः। कटुकौषधोपशमनीयस्य रोगस्य औषध उपशमनीयत्वे कस्य वा रोगिणः सितशर्करा प्रवृत्तिः साधयसि न स्यात् इति। सामान्यतया अर्थं वदामि। कश्चन रोगः अस्ति, कासः इति चिन्तयन्तु। कासः इत्युक्ते काफ् इति वदन्ति आङ्ग्लभाषायां, केम्मु कन्नडभाषायां वदन्ति इति भवति खलु तद्। सः रोगः, तस्य रोगस्य औषधद्वयम् अस्ति। एकम् औषधम् अस्ति कटु। कटु इत्युक्ते मरीचिका भवति, मरीचिकायाः यः रुचिः भवति सः कटुरुचिः। कृष्णमरीचस्य औषधं स्वीक्रियते तस्य कासस्य कृते। तद् औषधं कीदृशं भवति? बहु कटु भवति। खादनानन्तरं वेदना अनुभूयते। अन्यत् किञ्चन औषधम् अस्ति सितशर्करा औषधं। सितशर्करा इत्युक्ते शर्करा, शुगर्। शर्करायाः रुचिः कः? मधुररुचिः। तर्हि मधुरम् औषधम् एकम् अस्ति, कटु औषधम् अपरम् अस्ति। द्वयोः अपि परिणामः समानः। औषधद्वये यत्किमपि औषधं स्वीकरोति चेदपि सैड् एफेक्ट् न भवति। तर्हि रोगी किम् औषधं स्वीकरोति? यदि मतिमान् अस्ति, मस्तिष्के बुद्धिः अस्ति चेत् मधुरम् औषधमेव स्वीकरोति। यतोहि परिणामः समानः खलु। किमर्थं पुनः खादनेन वेदना अनुभूतव्या इति चिन्तयत्येव खलु। तद्वद् शास्त्रम् अपि कटु औषधवत् अस्ति, काव्यं मधुरौषधं वत् अस्ति। अतः इदानीं मया शास्त्रं पठनीयं वा काव्यं पठनीयं वा इति चिन्तने कृते यः तीक्ष्णमतिः चतुरमतिः अस्ति सः किं करोति? काव्यमेव पठामि इत्यग्रे गच्छति, शास्त्रं पठामि इति न। यतोहि काव्यात् अपि चतुर्वर्गफलप्राप्तिः, धर्मार्थकाममोक्षप्राप्तिः भवति। तद्वत् वेदादिशास्त्रेभ्यः अपि चतुर्वर्गफलप्राप्तिः भवति। अत एव अपरः श्लोकः एतस्मिन् विषये प्रसिद्धः अस्ति। एकवारं श्रावयामि, शृण्वन्तु केवलं। कटुकौषधवच्छास्त्रम् अविद्याव्याधिनाशनम् आस्वाद्यमृतवत् काव्यम् अविवेकगदापहम् इति। गदः इत्युक्ते रोगः। नामानं रोगं नाशयति काव्यम्, अविद्यां नाशयति वेदः इति एतस्य श्लोकस्य तात्पर्यम्। एवं दृष्टान्तमुखेन काव्यस्य प्रयोजनं, काव्यपठनकारणञ्च दर्शयित्वा विश्वनाथः अग्रे पुराणेषु काव्यविषये किम् उक्तं वर्तते इति किञ्चित् उपस्थापयति। मया पूर्वमेव उक्तं विश्वनाथः वेदविरोधी इति न चिन्तनीयम् इति। सः अपि पुराणेषु यत्किमपि उक्तमस्ति चेत् तद् अङ्गीकरोति। अत एव पुराणस्य ग्रन्थेषु विद्यमानान् श्लोकान् अत्र उदाहृतवान्। पश्यामः। तथा च काव्यस्य उपादेयत्वम्। उपादेयत्वम् इत्युक्ते ग्रहणयोग्यत्वम् इत्यर्थः। काव्यस्य उपादेयत्वं
अग्निपुराणेऽप्युक्तम् नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा कवित्वं दुर्लभं तत्र शक्तिस्तत्र सुदुर्लभा इति। लोके दुर्लभानि वस्तूनि कानिचन भवन्ति, तेषु नरत्वं दुर्लभम्। जीविनः बहवः सन्ति, तेषु नरत्वं दुर्लभं, मानवजन्म दुर्लभं वर्तते। विद्या तत्र सुदुर्लभा। विद्या इत्युक्ते आत्मविद्या इति। मोक्षं प्राप्तुं या विद्या अपेक्षते तस्याः विद्यायाः प्राप्तिः सुदुर्लभा। लोके कोटिशः जनाः सन्ति, तेषु मोक्षप्राप्तिविद्याम् अङ्गुलिमेयाः केचन एव प्राप्नुवन्ति, सा सुदुर्लभा। कवित्वं दुर्लभं तत्र, पुनः कवित्वम् अपि दुर्लभम्। अत एव लोके बहवः सन्ति, कवयः केचन एव। पुनः शक्तिस्तत्र सुदुर्लभा। शक्तिः इत्यस्य प्रतिभा इति। प्रतिभा नवनवोन्मेषशालिनी प्रज्ञा। नूतनानि चिन्तनानि सुन्दररूपेण मनसि सर्वेषां नागच्छन्ति। शक्तिस्तत्र सुदुर्लभा इत्यस्य अयमभिप्रायः। अतः अग्निपुराणे काव्यस्य विषये, कवेः विषये च एवम् उक्तम् अस्ति। पुनः त्रिवर्गसाधनं नाट्यम् इति च। त्रिवर्गाः के? चतुर्वर्गाः धर्मार्थकाममोक्षाः, त्रिवर्गाः आदिमत्रयः। आदिमाः त्रयः त्रिवर्गाः भवन्ति, धर्म अर्थ कामाः। एवं त्रिवर्गसाधनं नाट्यं। धर्मं साधयति नाट्यम्, अर्थं साधयति नाट्यं, कामं साधयति नाट्यम् इति अग्निपुराणे अपि उक्तम् अस्ति इति पुराणस्य प्रामाण्यं दर्शयति। न केवलम् अग्निपुराणे अपि च विष्णुपुराणे अपि काव्यस्य महत्त्वम् उक्तम् अस्ति। काव्यालापांश्च ये केचित् गीतकान्यखिलानि च शब्दमूर्तिधरस्यैते विष्णोरंशा महात्मनः इति। काव्यालापांश्च ये केचित् गीतकान्यखिलानि च कुर्वन्ति इत्यर्थः। ये काव्यालापं कुर्वन्ति, काव्यानि रचयन्ति, काव्यानि पठन्ति, काव्यानि गायन्ति, काव्यानि शृण्वन्ति, काव्यानि आस्वादयन्ति, तादृशाः जनाः। पुनः गीतकान्यखिलानि च, ये तावत् गीतं गायन्ति, ते गीतकान्यखिलानि च कुर्वन्ति, ते कीदृशाः? शब्दमूर्तिधरस्यैते विष्णोरंशाः महात्मनः। ये ये काव्यं कुर्वन्ति, गीतकानि गायन्ति, ते शब्दमूर्तिधरस्य। विष्णुः शब्दमूर्तिधरः इत्युच्यते। विष्णुसहस्रनाम्नि शब्दातिकः शब्दगुह्यो इत्यादिकम् आगच्छति। शब्दमूर्तिधरः तर्हि कः? विष्णुः। विष्णोः अंशाः, विष्णोः अंशभूताः भवन्ति के? ये काव्यादीनि कुर्वन्ति, काव्यादीनि पठन्ति, काव्यादीनि गायन्ति, ते। एवं काव्यस्य बहु प्राधान्यं वर्तते, बहु प्रयोजनं वर्तते इति कुत्र उक्तम् एतद्? विष्णुपुराणे अपि उक्तम् इति। एतावता काव्यप्रयोजनम् इति भागः समाप्तः। परीक्षायां यदि 20 अङ्कानां कृते काव्यप्रयोजनम् इति प्रश्नः भवति, तर्हि भवद्भिः चतुर्वर्गफलप्राप्तिः सुखादल्पधियामपि इत्यारभ्य विष्णोरंशा महात्मनः इति यावत् यद्यद् पठितं तत्सर्वं स्मृत्वा लेखनीयं। भवतां सन्देहः स्यात्, 20 अङ्कानां कृते काव्यप्रयोजनम् इति पृष्टम् अस्ति। विश्वनाथेन साहित्यदर्पणे एका एव कारिका, चतुर्वर्गफलप्राप्तिः सुखादल्पधियामपि काव्यादेव यतस्तेन तत्स्वरूपं निरूप्यते इत्युक्तम् अस्ति। कथं लिखामः इति। एतावन्तः अंशाः अपि तस्याः कारिकायाः एव विवरणरूपेण वर्तन्ते। अतः एतावत्पर्यन्तं यद् वयं जानीमः तद् लेखितुं शक्नुमः। अग्रे अस्ति, पङ्क्तिं पश्यामः। तेन हेतुना काव्यस्य स्वरूपं निरूप्यते इति। इदानीम् एवं प्रयोजनम् उक्त्वा
काव्यं नाम किम् इति विषये उपक्रमं करोति इति काव्यं नाम किम् इति विषयम् आरभते इत्यर्थः। काव्यस्य लक्षणं किम् इति वयम् अग्रे श्रोष्यामः। मधुरभाषा संस्कृतं मृदुलभाषा संस्कृतं मृदुलमधुरमनोहरामृततुल्यभाषा संस्कृतम्